पूर्वतनश्लोकानामेव अभ्यासं कृतवन्तः इति मन्ये। इदानीम् अत्र आरभ्यते विद्वत् पद्धतिः इति। एतस्मात् पूर्वं मूर्खपद्धतिः कथं भवति, मूर्खाणां स्वभावाः के, मूर्खाः कथं व्यवहरन्ति, मूर्खाः कथं केवलं स्वविषयमेव वदन्ति, अन्येषां वचनं न शृण्वन्ति, मूर्खाणां चिन्तनं कथं भवति, तैः साकं सङ्गतिः कथम् अत्यन्तं कष्टकरम् इति सर्वमपि वयम् अवगतवन्तः। इदानीं वयं विद्वज्जनानां गुणः कथं भवति, विद्वज्जनाः कथं व्यवहरन्ति इति सर्वमपि द्रष्टुं प्रयत्नं कुर्मः। वयं सर्वेपि प्रवेशप्रविष्टाः, अग्रे परिचयप्रवेष्टारः स्मः इति मन्ये। परिचयप्रवेष्टारः इत्युक्ते अस्माकं संस्कृतस्य प्रवेशः अभवत्। वयं परीक्षार्थं न पठामः, परन्तु ज्ञानार्थं पठामः। परीक्षा यद्यत् पृच्छन्ति तस्य उत्तरं केवलं दद्मः। तथा भवति अस्माकं, तथा भवतु अस्माकं चित्तं चिन्तनं च। इदानीम् अत्र श्लोकः वर्तते। श्लोकः तु बहु दीर्घः अस्ति, सर्वैरपि एतद् अवगम्यते इति मत्वा अहम् अग्रे गन्तुमिच्छामि। श्लोकमेकवारं पठामि, वयं सर्वेपि मत्साकं पठितुमर्हन्ति। परन्तु एकः वा मत्साकं पठति चेत् वरं, यः कोऽपि वा अन्म्यूट् कृत्वा अहं पाठयामि, भवान् वा भवती वा मत्साकम् अहं वदिष्यामि, भवती एकवारं वदति चेत् अन्येषां कृते उपयोगाय भवति। अस्तु वा? यः कोऽपि वा या कापि वा कृपया अन्म्यूट् करोतु। अहं श्लोकस्य अर्धभागं वदन् गच्छामि, प्रत्येकस्याः अपि पङ्क्तेः भवान् वा भवती वा कृपया तथैव अनुवर्तताम्। अन्ये जनाः तम् अनुसरेयुः। अस्तु वा? शास्त्रोपस्कृतशब्दसुन्दरगिरः, शास्त्रोपस्कृतशब्दसुन्दरगिरः, शिष्यप्रदेयागमा, शिष्यप्रदेयागमा, विख्याताः कवयो वसन्ति विषये, विख्याता कवयो वसन्ति विषये, यस्य प्रभोर्निर्धनाः, यस्य प्रभोर्निर्धनाः, प्रभोर्निर्धनाः, तज्जाड्यं वसुधाधिपस्य कवयो, तज्जाड्यं वसुधाधिपस्य कवयो, ह्यर्थं विनापीश्वराः, कुत्स्यास्युः कुपरीक्षका, हिमणयो, यैरर्घतः पातिताः, सम्यक्। एतस्य श्लोकस्य सन्दर्भे वयं कविशब्दस्य तथा गुरुशब्दस्य संयोगं किञ्चित् दृष्टवन्तः। अत्र पश्यन्तु, अत्र इदानीं सर्वेषामपि शब्दानां प्रयोगः कथं भवितुमर्हति इति वयं किञ्चिदिव ज्ञातुं प्रयत्नं कुर्मः। अतः श्लोकस्य अध्ययनं कथं कर्तुं शक्यते इति मया पूर्वम् उक्तमस्ति इति मन्ये। गिरः इति शब्दः, गीः गिरौ गिरः इति
तत्र प्रथमाविभक्ति बहुवचनम् आगमाः इत्यपि भवति विख्याताः इत्यपि भवति कवयो कवयः इत्येव शब्दः अत्र भवति तथैव निर्धनाः इति सर्वेपि प्रथमाविभक्ति बहुवचनान्तशब्दाः पुनः अत्रापि कवयो अस्ति कवयः इति अत्रापि कवयो कवयः इत्येव अस्ति विनापीश्वराः इत्यत्रापि प्रथमाविभक्ति बहुवचनमेव अस्ति कुत्स्याः पुनः प्रथमाविभक्ति बहुवचनमस्ति कुपरीक्षकाः अत्रापि पुनः प्रथमाविभक्ति बहुवचनमस्ति मणयः इत्यपि बहुवचनमेव अस्ति प्रथमाविभक्ति पातिताः इत्यत्रापि प्रथमाविभक्ति बहुवचनमेव अस्ति यदा वयं श्लोकस्य चिन्तनं कुर्मः एतेषां शब्दानां प्रथमं रूपं ज्ञातुं प्रयत्नं कुर्मः तदनन्तरं तेषां रूपानुसारम् अर्थः कः भवति इति वक्तुं शक्यते एव इदानीम् एकैकस्यापि शब्दस्य अर्थः कः भवति इति चिन्तनस्य आरम्भं कुर्मः चिन्तनम् आरभामहे शास्त्र उपस्कृत इति शब्दः अस्ति यः कोऽपि वा या कापि वा म्यूट् कृत्वा वक्तुमर्हति अत्र कः सन्धिः स्यात् शास्त्रोपस्कृत इत्यत्र शास्त्र उपस्कृत इति विच्छेदः भवितुमर्हति गुणसन्धिः अकारस्थे ओकारः भवति अस्तु वा तथैव उपस्कृत इत्युक्ते अलङ्कृत इत्यर्थः शास्त्रेण अलङ्कृत शब्द सुन्दर गिरः इत्यत्र गीः नाम वाणी इत्युक्ते देवानां वचनम् इत्यस्मिन् अर्थे महोदय वदतु भगिनि शेर् कर्तुं शक्नोति वा महोदय शेर् न कुर्वन्नस्मि शेर् नास्ति वा इदानीं शेर् अस्ति भगिनी शेर् अस्ति एव भगिनी तत्र नागराज MC ब्राकेट् मध्ये प्रेजेंटेशन् इति भवति तद् एकवारं सेलेक्ट् करोतु चेत् आगच्छति धन्यवादः अस्तु इदानीं शास्त्रोपस्कृत शब्द सुन्दरगिरः इत्यत्र शास्त्रद्वारेण अलङ्कृत शब्दानां सुन्दर वाणीयुताः इति तत्र प्रयोगः शब्दाः अपि सुन्दराः सन्ति वाणी अपि सुन्दरी अस्ति केन कृतं येन केनापि वा न सः शास्त्रेण अलङ्कृतः अस्ति पूर्वम् अस्माकं देशे कवयः इत्युक्ते शास्त्रेषु पण्डिताः इत्येव आसन् परन्तु इदानीं परिस्थितिः व्यत्यस्ता अस्ति यः कोऽपि रचयितुमर्हति किं रचयितुमर्हति यत् किमपि वा भवतु सः लेखितुमर्हति चेत् सः पद्यरूपेण लिखति चेत् सः कविः भवितुमर्हति दोषाय न परन्तु यः परिपूर्णं जानाति सः लिखति चेत् किं भवति यः किमपि अज्ञात्वा लिखति चेत् तस्य स्वारस्यं न भवति परन्तु स्थानं तदेव भवति इत्येव अत्र अस्माभिः ज्ञातव्यः विचारः शिष्यप्रदेयागम आगमो नाम विद्या ज्ञानम् अतः शिष्यप्रदेय आगमाः इत्युक्ते ये शिष्यान् प्रति दातुमपि विद्यावन्तः भवन्ति तादृशाः विख्याताः कवयः मया पूर्वम् उक्तमस्ति पुनः उच्यमानः विचारः नाम संस्कृतभाषायां सूत्रं किमस्ति विशेषणविशेष्ययोः कोऽपि वदति वा यल्लिङ्गं यद्लिङ्गं यद्वचनं अनन्तरं श्लोकं सम्यक् न जानामि किन्तु लिङ्गं वचनं विभक्ति
श्लोकं न जानाति इति उक्तवती किल? किं श्लोकं न जानाति? यल्लिङ्गं यद्वचनं या विभक्तिः विशेषस्य तल्लिङ्गं तद्वचनं सा विभक्तिः विशेषणस्य। अत्रापि पश्यतु, या विभक्तिः इति अत्र स्त्रीलिङ्गे अस्ति, अतः विभक्तिः इति शब्दः कस्मिन् लिङ्गे भवति? स्त्रीलिङ्ग। स्त्रीलिङ्ग भवति। विभक्तिः इति शब्दः स्त्रीलिङ्गशब्दः, अस्तु वा? अतः अग्रे गन्तव्यं चेत् विख्याताः कवयः लिङ्गविभक्तिवचनविचारे विशेष्यस्य विशेषणस्य अविनाभावसम्बन्धः नाम उभयोरपि समानं रूपं भवति। विख्याताः कवयः वसन्ति। कथं वसन्ति? निर्धनाः वसन्ति इत्युक्ते केचन कवयः सन्ति। ते कथं सन्ति इत्युक्ते ते शास्त्रसम्पन्नाः सन्ति, काव्यं कर्तुम् अर्हाः सन्ति, शिष्येभ्यः दातुमपि समर्थाः सन्ति, शिष्येभ्यः ते सर्वदा पाठयन्ति च, ते विख्याताः अपि सन्ति। परन्तु समस्या नाम ते निर्धनाः। निर्धनाः नाम तेषां समीपं धनं नास्ति। यस्य प्रभोः, षष्ठीविभक्ति एकवचनं, यस्य प्रभोः विषये, यस्य प्रभोः देशे, यस्य प्रभोः, यस्य नृपस्य देशे, सप्तमी विभक्तिः विषये इत्यस्मिन् अर्थे कवयः, विख्याताः कवयः, शिष्यप्रदेयागमाः, शास्त्रोपस्कृतशब्दसुन्दरगिरः निर्धनाः वसन्ति चेत् इति अत्र प्रथमः भागः। अवगतमिति मन्ये। एकः राजा अस्ति, सः महान् सन्तुष्टः अस्ति, तस्य देशे पूर्णतया सुभिक्षा एव अस्ति, तत्र अनेके कवयः वसन्ति। ते कथं सन्ति? ते शास्त्रेण अलङ्कृताः, तेषां काव्यरचना सामर्थ्यम् अस्ति, ते शिष्येभ्यः पाठयन्ति, ते विख्याताः अपि सन्ति। यदि एतादृशाः कवयः यस्मिन् कस्मिन् वा देशे निर्धनाः भवन्ति चेत् तत् जाड्यं वसुधाधिपस्य। जाड्यं नाम रोगः, जडस्य भावः जाड्यं, तत् जाड्यम् इति अत्र विचारः। अत्र तत् जाड्यं कथं तज्जाड्यम् अभवत् इत्यत्र पुनः किञ्चित् सन्धिविषये किञ्चिदिव द्रष्टुं प्रयत्नं कुर्मः। यस्य कस्यापि वा एतत् संस्कृतविषये आश्चर्यम् इति चिन्त्यते चेत् इदानीं तस्य कृते अवकाशः अस्ति, वर्तते। किं नाम? कश्चन सूत्रमस्ति संस्कृते। ओहो तुना टुः इति अत्र सूत्रमस्ति। अत्र विचारः कः इत्युक्ते तस्य व्याख्यानं क्रियते अग्रे। अत्र विचारः नाम सामान्यतः एतस्य नाम च्युत्वसन्धिः इति भवति। च्युत्वसन्धिः सामान्यतः न व्यञ्जनसन्धिः इत्युक्ते अर्थः कः नाम यदि पदद्वयं भवतः अत्र तु अन्यः शब्दः कश्चन भवति, अत्र समस्या नास्ति। परन्तु अत्र व्यञ्जनवर्णः कोऽपि वा भवेदेव। पूर्वपदस्य अन्तिमवर्णः सदा सर्वदा
व्यञ्जनमेव भवेत्। उत्तरपदे तत्र विकल्पः अस्ति, समस्या नास्ति तत्र। किमर्थं समस्या नास्ति नाम तत्र व्यञ्जनं वा भवतु, स्वरो वा भवतु, विसर्गस्य तत्र विचारः नास्ति। यतोहि यः कोऽपि वा पदं यत्किमपि वा पदं शब्दः विसर्गेण नारभते वा। अतः पूर्वपदस्य अन्तिमवर्णं तु अन्तिमवर्णस्य सदा व्यञ्जनत्वमेव भवति। अतः अस्य नाम एव व्यञ्जनसन्धिः। येषाम् इदानीं केचन उच्यन्ते सन्धयः, तेषां सर्वेषामपि तत् व्यञ्जनसन्धिः इत्येव तेषां वचनं, तेषां नाम। अत्र कश्चन सूत्रं तु दत्तमस्ति। तत्र विशेषः कः नाम सकार वर्ग एतयोः पुरतः यदि शकार चवर्गः भवति चेत् वर्गः भवति चेत् पूर्वपदं तत् एतेषां संयोगेन कापी पेस्ट अथवा कट एंड पेस्ट भवति। किमेतत् इत्युक्ते किञ्चित् चिन्तयतु। अत्र कति शब्दाः सन्ति नाम कति अक्षराणि सन्ति नाम स्तोः श्चु न श्चुः इति अक्षरचतुष्टयमेव अस्ति। परन्तु अत्र किञ्चिदिव विकल्पाः कथं भवन्ति इति चिन्तयन्तु। स तवर्गः नाम त थ त थ न एतेषां पुरतः यदि श च छ च च ञ एतेषां योगे किं भवति नाम एवं भवति कापी पेस्ट। नावगतं किल इति केषाञ्चन मनसि भवति। चिन्ता मास्तु, अत्यन्तं सुलभमस्ति विचारः। सुलभमिति वदामि, तत् सत्यं वा असत्यं वा इति भवन्तः वदन्तु। इदानीम् अत्र विकल्पाः कति भवितुमर्हन्ति। विकल्पाः नाम चाइस्। किञ्चिदिव चिन्तयन्तु। 4 अक्षराणि सन्ति। अत्र सूत्रमुक्तमस्ति। विशेषः नाम सकारस्य पुरतः शकारः, सकारस्य पुरतः चकारः, सकारस्य पुरतः छकारः, सकारस्य पुरतः जकारः, सकारस्य पुरतः झकारः, सकारस्य पुरतः ञकारः भवति चेत् सकारः शकारः भवति। अवगतमिति मन्ये। तथैव पुनः चिन्तयन्तु कथमस्ति अस्माकं वैयाकरणस्य चिन्तनमिति। तकारः अस्ति, तकारस्य पुरतः यदि शकारः वा चकारः वा छकारः वा जकारः वा झकारः वा ञकारः वा भवति चेत् तकारः चकारं प्राप्नोति। तर्हि थकारः पुनः एतेषां पुरतः भवति चेत् छकारं प्राप्नोति। दकारः पुनः एतेषां पुरतः आगमिष्यति चेत् भवति चेत् अथवा दकारस्य पुरतः एते भवन्ति चेत् सर्वेपि जकारं प्राप्नोति इत्यत्र चिन्तयन्तु। अक्षरचतुष्टये सः सूत्रं वदति, परन्तु अत्र विकल्पाः कति भवितुमर्हन्ति। मया उक्तं किल, ಒಂದನ್ನು ಕಲಿಯಿರಿ ಮೂರನ್ನು ಉಚಿತವಾಗಿ ಪಡೆಯಿರಿ। सः शब्दः, एषः शब्दः, कः शब्दः, तथैव यः शब्दः। तथैव अत्रापि तकारस्य पुरतः यस्य कस्यापि वा एतेषां वर्णानां प्रयोगः भवति चेत्, परः भवति चेत् तकारः सर्वदा चकारं प्राप्नोति।
तकारः झकारं प्राप्नोति इत्युक्ते तत्र चिन्तनं कथं स्यात् इत्युक्ते अत्र कति विकल्पाः भवितुमर्हन्ति नाम 6 into 6 36 फार्म्स् कति अक्षरेषु केवलम् अक्षरचतुष्टये ನಾಲ್ಕೇ ನಾಲ್ಕು ಅಕ್ಷರಗಳಲ್ಲಿ 36 ರೂಪಗಳನ್ನು ತೋರಿಸುವಷ್ಟು ಚಿಕ್ಕದಾದಂತಹ ಪುಟ್ಟದಾದಂತಹ ಎನ್ಕ್ರಿಪ್ಟೆಡ್ ಭಾಷಾ अस्ति ಸಂಸ್ಕೃತ ಭಾಷಾ इदानीम् अस्य उदाहरणं किमर्थम् इति प्रश्नः पृच्छ्यते चेत् इदानीं किमस्ति तत् जाड्यम् इति भवति अत्र कथम् इत्युक्ते तकारस्य पुरतः जकारः आगतः अस्ति अतः इदानीं किं भवति तकारस्य पुरतः जकारः आगतः इति कारणेन तद् जकारत्वमेव प्राप्नोति अतः किं भवति तज्जाड्यम् इति भवति तत् जाड्यं तज्जाड्यम् इति भवति यदक्षरम् अत्र भवति तदेव अत्र रिपीट् भवति तर्हि तत्र जकारः पुनः तज् इति किमर्थम् अभूत् नाम तकारः युक्तः अस्ति तत्र तत् जाड्यं तज्जाड्यम् एतस्य नाम ष्टुत्वसन्धिः इति उक्तं मया एतस्य अपरः अस्ति कश्चन बन्धुः सहोदरः तस्य नाम अस्ति सुनाष्टुः इति सूत्रम् एतस्य ष्टुत्वसन्धेः अनुजः अस्ति तस्य नाम ष्टुत्वसन्धिः तावदेव कष्टमेव नास्ति ष्टुत्वसन्धिः कथं भवति इत्यत्र एतस्यैव कापी पेस्ट् तकार तवर्गः तर्हि पुनः अग्रे शकार तवर्गः भवति चेत् किं भवति पुनः कापी पेस्ट् एतस्य अनुजः अभवत् किल एषः इत्युक्ते एतेषां पुरतः यदि शकारः अथवा ट थ ट ध न इत्यक्षराणां प्रयोगे किं भवति पुनः कापी पेस्ट् एतस्य उदाहरणम् अत्र प्राप्तम् अस्मभ्यम् इदानीम् अग्रिमः उदाहरणस्य वयमेव कदाचित् अग्रे कुर्मः अथवा पूर्वमस्ति चेत् तदपि अन्विषामः प्रतिदिनमपि एकैक व्याकरणांशः उच्यते इदानीं वयं प्रायः कतमे श्लोके स्मः एतस्य 18तमः श्लोकः इति मन्ये इत्युक्ते वयं किं कुर्मः प्रतिदिनमपि पूर्वतने श्लोके एतस्य उदाहरणमस्ति वा एषः विचारः उक्तः अस्ति वा इति वयं किञ्चित् प्रयत्नं कुर्मः द्रष्टुम् अतः एतस्य नाम ष्टुत्वसन्धिः इति भवति पूर्वतनस्य नाम ष्टुत्वसन्धिः इति भवति अतः तत् जाड्यं कस्य इत्युक्ते तज्जाड्यं वसुधाधिपस्य वसुधा नाम भूमिः भूमेः अधिपतिः राजा वर्तते इदानीम् अस्माकं मनसि कश्चन भ्रमः भवति भूमिः इत्युक्ते द होल अर्थ किल इति भवति परन्तु जमीन इति उच्यते चेत् तदपि भूमिरित्येव अर्थः जमीन्दार् इत्युक्ते ओ जमीन्दारः वा इति कथयामः कुतः एवं भावः अस्माकं मनसि कुतः नाम कन्फ्यूजन् कर्तुम् अयं महान् अवकाशः यदि वयं वदामश्चेत् अहं वदामि चेत् अहं संस्कृतं जानामि इति कथयामि चेत् अस्माकं किमस्ति मनस्थितिः ओ भवान् सर्वं जानाति वा इति प्रश्नः भवति अहम् उक्तवान् वा अहं सर्वं जानामि इति नैव अहं संस्कृतं जानामि इति उक्तवान्
एवं प्रश्नं वयं फिजिक्स् जनेभ्यः, केमिस्ट्री जनेभ्यः, आङ्ग्लजनेभ्यः न पृच्छामः एव। अत्र कोऽपि वा कापि वा वक्तुम् अर्हति, निम्गे इंग्लिश् बरुत्ता इति कोऽपि पृच्छति चेत् ओ बरुत्ते इति कथयामश्चेत् हागिद्रे इमिडियेट्लि कथय पद्य हेळि नोडोण इति कोऽपि पृच्छति वा? किमर्थम् इत्युक्ते अस्माकं मनसि आपातिताः एते विचाराः, यत् संस्कृतं ज्ञातव्यं चेत् सर्वमपि ज्ञातव्यम्, नो चेत् भवान् किमपि न जानाति इति। न, तथा नास्ति। सर्वः सर्वं न जानाति। परन्तु यदि तादृशाः श्रेष्ठाः कवयः, ये शास्त्रज्ञाः सन्ति, ते सम्यक्तया काव्यं कर्तुम् अर्हन्ति, शिष्येभ्यः ज्ञानमपि ददति, यच्छन्ति, विख्याताः अपि सन्ति, परन्तु निर्धनाः सन्ति। यस्य प्रभोः, यस्य नृपस्य राज्ये तादृशाः वसन्ति चेत् तत् वसुधाधिपस्य जाड्यम्। कवयस्तु अर्थं विनापि ईश्वराः, अर्थं विनापि ते जीवितुमर्हन्ति, ते जीविताः सन्ति। विना अर्थमपि ते ज्ञानिनः एव। धनं नास्ति चेत् ते अज्ञानिनः इति नास्ति। विनापि ईश्वराः नाम, ईश्वराः इत्युक्ते अत्र अर्थः, ते अद्यापि जीवन्ति, तथापि ते सर्वेपि श्रेष्ठाः एव। अत्र कविः एकम् उदाहरणं ददाति। को विशेषः तत्र? कुत्स्याः स्युः परीक्षकाः। परीक्षकः नाम यः परीक्षणं करोति। अत्रापि कश्चन सन्धिः अस्ति। वयं किञ्चिदिव पश्यामश्चेत् कुपरीक्षकाः इत्यत्र, परीक्षका इत्यत्र पुनः परीक्षकाः इति शब्दः भवति। परि इति शब्दः उपसर्गः इति कथ्यते। उपसर्गः कुत्र भवति इत्यत्र वयं सर्वेपि जानीमः। कुत्र भवति उपसर्गः? कोऽपि वा कापि वा अन्म्यूट् कृत्वा। कुत्र भवति उपसर्गः सामान्यतः? धातोः पूर्वं भवति चेत् अत्रापि ईक्ष इति कश्चन धातुः अस्ति। तस्मात् पूर्वं परि इति उपसर्गः आगतः अस्ति। अतः परीक्षा, परीक्षा इति शब्दः। तत्र वयं जानीमः किञ्चिदिव, पुनः अत्र परिचयं ददत्तस्मि। केचन एवमपि शब्दाः सन्ति संस्कृतभाषायां। तेषां विशेषः नाम तेषां मध्ये धातुः अस्ति, तथापि ते नामपदस्य रूपम् आवहन्ति। इत्युक्ते ते नामपदा शब्दाः अपि तत्साकं तेषां मध्ये धातुरपि अस्ति इत्यत्र एक्शन अपि अस्ति, क्रिया अपि तत्र वर्तते। क्रियाकरण विषये अपि संस्कृतभाषायां प्रयोगाः सन्ति। तर्हि तस्य किम् इति वदन्ति संस्कृतभाषायाम् इत्युक्ते तस्य नाम कृदन्तः। इदानीं वयं जानीमः धातोः पुरतः धातोः तिङ् प्रत्ययस्य प्रयोगे तत् तिङन्तः इति भवति। प्रातिपदिकः इत्यस्य सुप् प्रत्ययस्य योगेन तत् सुबन्तः इति भवति। सुबन्तानां सामान्य नाम किम् इत्युक्ते सुबन्तानां सामान्यं नाम नामपदम्। संस्कृतभाषायां तदेव ग्रीक् भाषायाः अर्थः नाम इत्युक्ते वयं नेम् इति कथयामः, ते ग्रीक् भाषायां नौन् इति उक्तवन्तः। वयं सर्वनामपदम् इत्यस्य नाम ते उक्तवन्तः प्रोनौन्। अस्माकं भाषायां चिन्तयन्तु, तथैव क्रियापदानि सन्ति, यत्र धातवः भवन्ति, क्रियापदानि भवन्ति, क्रियापदेषु धातवः भवन्ति। ते
किमपि क्रियां सूचयन्ति परन्तु तेषां स्वसामर्थ्यं नास्ति शब्दरूपेण भवितुम् तेषां पुरतः युक्तः भवति प्रत्ययः तेषां प्रत्ययानां नाम तिङ् इति दत्तं केन पाणिनिना अथवा पूर्वसूरिभिः अतः संस्कृतभाषायां क्रियापदम् इत्यस्य अपरं नाम तिङन्तः इदानीं किमपि उक्तं किल अन्यत् किमपि इत्युक्ते तत्र पुनः कश्चन अन्तः अस्ति तस्य नाम कृदन्तः इत्युक्ते प्रत्ययस्य नाम किं भवति कृत् प्रत्ययः भवति यथा सुबन्तः यथा तिङन्तः तथैव तृतीयः कश्चन अस्ति तस्य नाम कृदन्तः सुबन्तं ज्ञातवन्तः वयं किञ्चिदिव तथैव तिङन्तमपि ज्ञातवन्तः वयं किञ्चिदिव इदानीं कृदन्तस्य अद्य परिचयः अभूत् तर्हि अस्य विस्तारः यदा कदा भवति तदा पश्यामः अस्तु वा कुत्स्याः स्युः कुपरीक्षकाः कुत्स्याः नाम निन्दिताः इदानीं स्युः इति शब्दः अत्र प्रयुक्तः अस्ति कोऽपि वा कापि वा अन्म्यूट् कृत्वा एतस्य रूपं वक्तुमर्हति वा स्युः शब्दस्य रूपं किम् शीघ्रं विधिलिङ्ग् अत्यन्तं समीचीनं रूपम् अन्यत् तस्य लिङ्गविभक्तिवचनमस्ति चेत् तत् वदतु अन्यत् किमपि तस्य अग्रे अस्ति चेत् प्रथमपुरुष बहुवचनं कस्मिन् किम् अग्रे विधिलिङ्गलकारस्य प्रथमपुरुष बहुवचनम् इति पूर्णतया वचनं भवेत् इदानीं यस्मै कस्मै वा पुनः भवति एव वक्तुमर्हति तर्हि प्रथमपुरुष बहुवचनं लट्लकारे किं भवति अन्ति सन्ति सन्ति अस्तु वा लट्लकारे किं भवति अन्तु पठन्तु भविष्यति इति भवति असधातु भविष्य भूधातु अनयोर्मध्ये सम्बन्धः महान् सम्बन्धः अस्ति अतः भविष्यति इति भवति इदानीं लोट्लकारे वदतु पठन्तु अन्तु सन्तु सत्यं समीचीनं सन्तु इति शब्दस्य क्वचित् उल्लेखं दृश्यते भवती श्रुतवती अस्ति वा कुत्रापि उल्लेखः अस्ति वा सन्तु इति शब्दस्य समीचीनं उत्तरं सर्वे सन्तु निरामयाः शब्दाः सन्ति अस्माकं मुखे एव सन्ति तस्य बहिरागमनम् अत्र आवश्यकं चित्ते तस्य स्मरणम् आवश्यकं तथैव लङ्लकारे किं भवितुमर्हति अपठन् अपठन् तदेव रूपम् अत्र किं भवति स्युः शब्दस्य स्यून् मम किं ग्रामः हासनः इति हासनम् इति मण्डलं हासन् इति कथयन्ति केचन इदानीं भवती उत्तरं ददातु एतस्य लङ्लकाररूपं किं भवति स्यात् स्यात् विधिलिङ्गलकारस्य प्रथमपुरुषे एकवचनं लङ्लकारे किं भवति अहमेकं उक्तवान् अस्मि लङ्लकारे भूतकालार्थे आसन् सत्यं हासन् इति अहं क्लू दत्तवान् आसम् अथवा तत् आसीत् आस्ताम् आसन् इति भवति तत्र रूपम् अतः कुपरीक्षकाः प्रायः अत्र पुनः श्लोकं प्रति आगच्छामः कुपरीक्षकाः कुत्स्याः स्युः ये कुत्सितरूपेण परीक्षां कुर्वन्ति ते सर्वेपि निन्दितुम् अर्हाः किं मणयः अर्घतः पातिताः यैः अर्घतः मणयः पातिताः अर्घः नाम दोषः इत्यर्थः अनर्घम् अनर्घ्यम् इति वदामः किल दोषरहितम् अर्घतः दोषेण
ते पातितवन्तः कस्य दोषेण तस्य कुपरीक्षकः स्वदोषेणैव मणयः तत्र पातिताः ते सर्वेपि बहिष्कृताः सः दोषः कस्य इत्युक्ते परीक्षकस्य एव अत्र कुतः अत्र परीक्षकः आगतः नाम यदि प्रभोः देशे नृपस्य देशे पंडिताः कवयः यद्यपि विख्याताः यद्यपि शिष्येभ्यः ते विद्यादानं कुर्वन्तः सन्ति यद्यपि ते काव्यं रचितुं समर्थाः सन्ति यद्यपि ते शास्त्रालङ्कारं कुर्वन्तः सन्ति यदि ते निर्धनाः सन्ति तर्हि सः दोषः राज्ञः अथवा नृपस्य एव वसुधाधिपस्य एव दोषः न तु कवेः इत्युक्ते महाराजः अथवा नृपः सर्वदा पंडितानाम् आश्रयं दद्यात् पंडितेभ्यः सः आश्रयं दद्यात् इति अत्र विद्वद् पद्धति विषये कविः वदन्नस्ति विदुषः ये भवन्ति तेषां कृते गौरवम् अर्पणीयम् यदि तेभ्यः गौरवं न दत्तं चेत् प्रायः ततो राज्ञः दोषः महाराजस्य दोषः न तु कवेः इदानीम् अस्माकं मनसि किमस्ति यदि यः कोऽपि वा जनः सम्यक्तया संस्कृतं जानाति यदि सः निर्धनिकः अथवा सः निर्धनः अस्ति चेत् सः सर्वमपि पठितवान् अस्ति परन्तु बहु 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 कष्टेन अस्ति कस्य वा इच्छा तस्मिन् जीवने इति कथयन्ति चेत् तत् नृपस्य कृते कृतावमतिः नृपस्य अवमतिः अवमानं न तु कवेः इत्यत्र विद्यायाः कृते अस्माकं गौरवं कीदृशमस्ति अतः पूर्वं किं भवति स्म आस्थानपण्डितः आस्थानकविः इति सर्वत्रापि प्रसारः आसीत् अत्र बहवः मैसूरुजनाः सन्ति इति कारणेन डॉक्टर आर् श्यामाशास्त्री विषयं कृपया सर्वेपि किञ्चित् पठन्तु इति अहं निवेदयामि ते कीदृशाः महान्तः जनाः आसन् इति जर्मनी देशस्थाः जनाः वदन्ति स्म मैसूरु महाराजेभ्यः तत्र अवकाशः नासीत् परन्तु मैसूरु महाराजाः तावत् श्यामाशास्त्री प्रदेशीयाः इति ज्ञात्वा तेभ्यः वयम् अधिकं गौरवं दद्मः अतः श्यामाशास्त्री महोदयस्य स्थानात् एते महाभागाः आगताः इति कारणेन इति ब्रुवन्ति तथा अस्ति तावत् शतवर्षेभ्यः पूर्वं घटितम् इदं घटनम् अतः संस्कृतभाषायाम् अपरमपि वाक्यमस्ति विद्वान् सर्वत्र पूज्यते यदि न पूजितः भवति चेत् विद्वान् सः विद्दुषः दोषः नास्ति परन्तु सः राज्ञः दोषः अतः महाराजाः राजानः सर्वदा सर्वेभ्यः पंडितेभ्यः सूक्तम् अवकाशं सर्वदा देयुः इति अत्र श्लोकस्य भावः अस्तु वा श्लोकः अवगतः इति मन्ये कुपरीक्षकस्य दोषः न खलु तस्य रत्नस्य इति अत्र अर्थः मणेः दोषः तत्र नास्ति परन्तु दोषः कुत्र वर्तते कुपरीक्षकस्य कुबुद्धौ दोषः अस्ति इति अत्र कवेः आशयः कवेः भावः श्लोकः अवगतः इति मन्ये अस्तु अस्तु महोदय अग्रिमं श्लोकं गच्छामः एक संशय महोदय भगिनि सन्धि अस्तु तत् प्लस जाड्यम half the plus ja सत्यं becomes half ja, is it? सत्यं Half ja. So स्वरः प्रविशति sorry.
तत्र स्वरः नास्ति किल तदनन्तरम् आम् अतः यदस्ति तदेव अन्यद् रूपं प्राप्य तथैव तिष्ठति. so the right half cha cha ja jha gna Yes. they all become half when No, you it is do not they all become half. The answer is actually I have added a there for our general understanding. Hmm. परन्तु सामान्यतः किं भवति नाम यदि तदर्धमेव अस्ति चेत् तदर्धमेव तिष्ठति, यदि तत् पूर्णमस्ति चेत् तत् पूर्णमेव तिष्ठति. उदाहरणार्थम् अस्तु अस्तु हा. एतत् जगत् इत्यस्ति, तद् एतत् जगत् इत्येव भवति. तत्र जकारस्य द्वित्वं भवति. कुतः नाम एतत् इत्येव तत्र अक्षरम् अस्ति. अस्तु अस्तु महोदय अस्तु वा? धन्यवादः. तस्मात् चलति किं भवति? अस्मात् जलति तस्मात् चलति इति. पुनः चकारस्य चकारः पुनः कुतः इत्युक्ते तत्र त इति व्यञ्जनमस्ति. अत्र कः सन्धिः अस्ति? व्यञ्जनं व्यञ्जनसन्धिरेव अस्ति. अतः व्यञ्जनस्य परः अन्यः वर्णः कोऽपि वा भवितुम् अर्हति. अस्तु अस्तु वा? अस्तु महोदय अस्तु तर्हि अग्रिमं श्लोकं प्रविशामः. अस्तु महोदय अस्तु. कापि वा अहं वदामि, कोऽपि वा मत्साकम् अथवा मम वदनानन्तरं वचनानन्तरं भवन्तः भवती वा भवान् वा कृपया वदतु. हर्तुर्याति न गोचरं किमपि शम् हर्तुर्याति न गोचरं किमपि शम् उष्णाति यत् सर्वदा पुष्णाति यत् सर्वदा अभ्यर्थिभ्यः प्रतिपाद्यमानमनिशम् अभ्यर्थिभ्यः प्रतिपाद्यमानमनिशम् अभ्यर्थिभ्यः इदानीं शिराविषये नास्ति, बेङ्गळूरुनगरस्य राजराजेश्वरी नगरमपि नास्ति. अभ्यर्थिः न अभ्यर्थिभ्यः अभ्यर्थिभ्यः प्रतिपाद्यमानमनिशम् अभ्यर्थिभ्यः प्रतिपाद्यमानमनिशम् प्राप्नोति वृद्धिं पराम् कल्पान्तेष्वपि न प्रयाति निधनम् विद्याख्यमन्तर्धनम् येषां तान् प्रतिमानमुज्झत नृपाः कस्तैः सह स्पर्धते अस्तु वा? इदानीम् एतेषां सर्वेषामपि शब्दानां विभक्तिं कृत्वा अहमद्य स्थापयामि. गुरुवासरे अग्रे बृहस्पतिवासरौ अस्य विचारः कः इति चिन्तयामः. अहं शब्दशः वदन् गच्छामि. सर्वेपि किञ्चित् ध्यानं दत्वा शृण्वन्तु. हर्तुः प्रथमं, द्वितीयं याति न गोचरं किम् अपि किमपि शं पुष्णाति यत् सर्वदा अपि अभ्यर्थिभ्यः प्रतिपाद्यमानम् एकमेव शब्दं परिपूर्णतया प्रतिपाद्यमानम् अग्रे अनिशं प्राप्नोति वृद्धिं परां कल्प अन्तेषु अपि न प्रयाति निधनं विद्याख्यम् अन्तर्धनम् अन्तः धनं येषां तान् प्रति मानम् उज्झत नृपाः कः तैः सह स्पर्धते इति पदविभागः एवं भवति. अद्यतन कक्षां समापितुं समयः आगतः इति मन्ये. यदि कोऽपि सन्देहः नास्ति चेत् गुरुवासरे अनुवर्तयामः. महोदय अत्र कल्पान्तः इति एकं पदं नास्ति वा? कल्प अन्त इति
सत्यं सत्यं यद्यपि एकमेव पदमस्ति तथापि अस्माकं पठनसन्दर्भे तत्र सन्धिरस्ति इति मया दर्शितम् अत्र अप्यर्थिभ्यः इत्यस्य अपि अर्थिभ्यः इति मया उक्तमस्ति सत्यं किल तथैव अत्रापि कल्प अन्तेषु अपि इति शब्दं विभागं कृत्वा मया उक्तमस्ति कल्पान्तमिति एक एव शब्दं ग्रहीतुम् अर्हति समस्या नास्ति तत् भवत्या युक्तं तत् युक्तमेव महोदय कस्तैः किं विभाजनं करणीयं काः प्लस् कः तथा तैः इति तत्र शब्दः भवति तत्र विसर्गसन्धेः प्रयोगः अस्तु वा महोदय यदा अस्तु महोदय वदामि तदा एतस्मिन् विषये भविष्यति अस्तु वा अस्तु महोदय धन्यवादः अस्तु अग्रे अस्तु अस्तु तर्हि संशयाः न सन्ति चेत् शान्तिमन्त्रं वदामः